श्रीयन्त्रोद्धारक हनुमत्स्तोत्रम् नमामि दूतं रामस्य सुखदं च सुरद्रुमम् श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभम् पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणम् रामप्रियतमं देवं भक्ताभीष्टप्रदायकम् नानारत्नसमायुक्तं कुण्डलादिविराजितं 32 स्वर्णपीठविराजितं 30 कोटिबीजसंयुक्तं 12 पद्मासनस्थितं देवं षट्कोडमण्डलमध्यगम् चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदि स्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं 16 श्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। श्रीऋणमोचकमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृडमाशु विनाशय ऋणरोगादिदारिद्र्यं
ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्टूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा श्रीपुरुषोत्तमस्तोत्रम् नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययम् सर्वलोकविदातारं सर्वलोकसुखावहम् पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकीयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत् सदा नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं 30,000,000,बीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदि स्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परं
अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृडमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्टूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवेक्षणं सर्वज्ञं निर्गुणं शान्तं
जगद्दातारमव्ययम् सर्वलोकविदातारं सर्वलोकसुखावहम् पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकीयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत् सदा नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं 32 स्वर्णपीठविराजितं 30 कोटिबीजसंयुक्तं 12 प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदि स्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोदितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं 16 श्लोकसंयुतं श्रवणं कीर्तनं वा
सर्वपापैः प्रमुच्यते। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृडमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्टूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययम् सर्वलोकविदातारं सर्वलोकसुखावहम् पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकीयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत् सदा नमामि दूतं रामस्य सुखदं च सुरद्रुमं
श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं 32 स्वर्णपीठविराजितं 30 द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदि स्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं 16 श्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृडमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः
तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्टूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययम् सर्वलोकविदातारं सर्वलोकसुखावहम् पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकीयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत् सदा। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं 30,000,000बीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदि स्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं
वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोदितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृडमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्टूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययम् सर्वलोकविदातारं सर्वलोकसुखावहम् पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं
परवरानां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकीयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत् सदा। इति श्रीपुरुषोत्तमस्तोत्रम् सम्पूर्णम्।